प्रकृत्या सुरम्यं विशालं प्रकामं सरितारहारैर्ललामं निकामं हिमाद्रिर्ललाटे पदे चैव सिन्धुः प्रियं भारतं सर्वथा दर्शनीयं प्रियं भारतं सर्वथा दर्शनीयं। भारतम् अस्माकं गौरवम्, अस्माकं प्राणाधारभूतम्, अस्माकं सुन्दरं भारतं। छात्राः किं भवन्तः कदापि चिन्तितवन्तः यत् भारतम् इति पदं कथं निष्पन्नं भवति अथवा एतस्य व्युत्पत्तिः का? भवतु नाम अहमेव वदामि, अवधानपूर्वकं शृण्वन्तु तावत्। अस्मिन् भारतशब्दे भा इति रत इति च द्वौ भागौ स्तः। तत्र भा इत्येकः धातु यस्य अर्थो भवति प्रकाशः, कान्ति, आभा च। भारतशब्दस्य द्वितीयः भागः रत इति वर्तते। एतस्य अर्थः अस्ति लीनः। एवं प्रकारेण भारतशब्दस्य अर्थः भवति यत्र जनाः आन्तरिकप्रकाशे लीनाः भवन्ति तत् स्थानं भारतं। व्याकरणदृष्ट्या यदि पश्यामः तर्हि भरतशब्दात् अण् प्रत्ययस्य योगेन भारतम् इति शब्दः उत्पद्यते। नमो नमः प्रियछात्राः, अस्यां कक्षायां भवतां हार्दिकं स्वागतम्। अद्य वयम् अष्टमकक्षायाः दीपकम् इत्यस्य अष्टमपाठं पश्येत् कोणम् ऐशान्यं भारतस्य मनोहरं पठिष्यामः। अत्र वयम् अष्टराज्यानां प्राकृतिकसौन्दर्यस्य तत्रत्यानां दर्शनीयानां स्थलानाम् आजीविकायाः विषये च ज्ञास्यामः। प्रियछात्राः, वयं सर्वे जानीमः यत् भारतस्य उत्तरदिशायां हिमालयः, दक्षिणदिशायां हिन्दमहासागरः, पूर्वदिशायां सूर्योदयभूमिः अरुणाचलः, पश्चिमदिशायां च गुजरातप्रदेशो अस्ति। चतुर्षु दिक्षु एते शोभन्ते। परं किं भवन्तः जानन्ति वा यत् दिशः कति भवन्ति? सत्यमुक्तं, दिशः 10 भवन्ति। यथोक्तमपि एकस्मिन् श्लोके पूर्वाग्नेयी दक्षिणा च नैऋती पश्चिमा तथा वायवी चोत्तरैशानी ऊर्ध्वा चाधो द्विषो 10। पूर्वा आग्नेयी दक्षिणा नैऋती पश्चिमा वायवी उत्तरा ईशानी ऊर्ध्वा अधश्च। अद्य वयं ज्ञास्यामः यत् भारतस्य पूर्वोत्तरभागे कानि राज्यानि स्थितानि, पुनश्च तेषां सांस्कृतिकमहत्त्वस्य, प्राकृतिकसौन्दर्यस्य, भौगोलिकस्थितीनां च विषये मुख्यरूपेण पठिष्यामः। इदानीम् अहं पूर्वोत्तरभागे स्थितानाम् अष्टराज्यानां नामशः परिचयं पद्यद्वयमाध्यमेन वक्तुम् इच्छामि। तदेवम् अद्वयं मत्रयं चैव न त्रियुक्तं तथा द्वयं सप्तराज्यसमूहोऽयं भगिनीसप्तकं मतं। तेन युक्तो लघुभ्रातः सिक्किमः इति विश्रुतः पश्येत् कोणम् ऐशान्यं भारतस्य मनोहरम्। अद्वयम् अर्थात् अरुणाचलप्रदेशः, असमः। मत्रयम् अर्थात् मणिपुरं, मिजोरमः, मेघालयः, न नागालैण्ड्, त्रिपुरा। एतानि राज्यानि सप्तभगिन्यः इति नाम्नः प्रसिद्धाः सन्ति। भ्रात्रा सिक्किमेन सह सम्मिलितानि एतानि अष्टराज्यानि प्रथितानि। एतेषु राज्येषु सामाजिक, सांस्कृतिक, भौगोलिकदृष्ट्या अत्यधिका समानता दृश्यते। एतानि राज्यानि देशस्य अन्येभ्यः भागेभ्यः विशिष्टानि सन्ति। एतानि राज्यानि पूर्वहिमालयश्रेणीषु पत्तकाई-नागा-पर्वतशृङ्खलायां स्थितानि सन्ति, येषु नागा, मिजो, गारो, खासी, जयन्त्यादयः लघुपर्वतः सन्ति। एतदतिरिच्य नैकतुङ्गपर्वतेभ्यः अपि एतानि राज्यानि शोभन्ते।
सिक्किमराज्ये कञ्चनजङ्घा, अरुणाचलप्रदेशे काङ्ग्टो, नागालैंडे साबरमती, मणिपुरे माउंट आइसो, मिजोरमे फोंगपुई, मेघालये शिलोंग पीक, त्रिपुरायां बेटिंगशिब च इत्यादयः प्रसिद्धाः पर्वताः शोभन्ते। पूर्वोत्तरप्रदेशे नैकाः नद्यः अपि प्रवहन्ति। इतः दीर्घतमा ब्रह्मपुत्रनदी अरुणाचलप्रदेशात् अस्मात् च प्रवहन्ती बाङ्ग्लादेशं प्रविशति। अस्याः सहायकाः नद्यः दिबाङ्ग, लोहित, सुबनसिरी इत्यादयः सन्ति। एताभिः एषः सम्पूर्णः भूभागः सिञ्चितो भवति। एतस्य क्षेत्रस्य एका अपरा महत्त्वपूर्णा नदी बराक इत्यस्ति। अस्याः उद्गमस्थानं मणिपुरमस्ति। तीस्ता, देनसरी, कलादान्, गुमटी, मिण्टु चेत्यादयः अन्याः महत्त्वपूर्णाः नद्यः अपि अत्र प्रवहन्ति। एतानि राज्यानि प्राकृतिकसम्पद्भिः सुसमृद्धानि दृश्यन्ते। अत्र खनिजोपलब्धतायाः दृष्ट्या असमराज्ये इन्धनानिलः अर्थात् CNG इन्धनतैलं च प्रचुरमात्रायां प्राप्यते। अत्र एतादृशाः विशिष्टाः जन्तवः अपि प्राप्यन्ते ये विश्वे कुत्रापि न प्राप्यन्ते, यथा असमस्य एकशृङ्गः गण्डकः, अरुणाचलप्रदेशस्य हिमचित्रकः, सिक्किमस्य लोहितपाण्डा, कस्तूरीमृगः चेत्यादयः। पूर्वोत्तरराज्येषु वनराजी पुष्पाणाम् 800अधिकप्रजातयः प्राप्यन्ते। उत्तरपूर्वीराज्येषु जनजातीयसंस्कृतिः अपि अत्यन्ता समृद्धा अस्ति। क्षेत्रोऽयं जनजातिबहुलः अपि कथयितुं शक्यते। गारो, खासी, नागा, मिजो, लेप्चा प्रभृतयः बहवः जनजातयः दृश्यन्ते। पूर्वोत्तरराज्येषु आजीविकायाः मुख्यस्रोतांसि कृषिः, पशुपालन, हस्तशिल्पकलाः चेत्यादयः सन्ति। अत्र वंशवृक्षाणां वनानि प्राप्यन्ते। वंशाधिक्यकारणात् गृहनिर्माणसम्बन्धी वस्तूनि, वस्त्राणि, आभूषणादीनि अधिकांशतः तु वंशवृक्षैः एव निर्मितानि भवन्ति। इदानीम् अत्रत्यः वंशोद्योगः तु अन्ताराष्ट्रियां ख्यातिं प्राप्तोऽस्ति। वयं सर्वे जानीमः यत् भारतीयसंस्कृतिः विश्वे सुप्रसिद्धा अस्ति। संस्कृतेः विषये सत्यमेव उक्तं कविना श्रीरमाकान्तशुक्लमहोदयेन। वेशभूषा सनोपासना पद्धति क्रीडनामोद संस्कारवृत्त्यादिषु यद्भिन्नं सदप्यस्तभिन्नं सदा भूतले भाति तन्मानकं भारतम्। आहारस्य विषये ज्ञातुम् इच्छामः चेत् पूर्वोत्तरभारते मुख्य आहारः तण्डुलः अस्ति, यः शाकेन, मत्स्येन, मांसेन वा साकं खाद्यते। अद्यतनीयाः बालकाः, युवकाः, युवत्यः मोमो खाद्यमपि प्रसन्नमनसा खादन्ति। अस्य क्षेत्रस्य वेशभूषाः अतीव वैविध्यपूर्णाः सन्ति। जनाः हस्तनिर्मितानि वस्त्राणि धारयन्ति। मिजोरमप्रदेशे फनेकं, त्रिपुरे रीनै, असमप्रदेशे महिलाः मेखलाच्छादकं, पुरुषाश्च वेष्टि उत्तरीयञ्च धारयन्ति। अरुणाचलप्रदेशे जनजातयः मुख्यतया स्वसंस्कृतेः परिचायकानि, शिरस्त्राणि, विशिष्टराङ्कवः, निचोलश्च धारयन्ति। सांस्कृतिकदृष्ट्या अत्र नैकपर्वाणि अपि मन्यन्ते, यथा असमस्य बिहु, अरुणाचलप्रदेशस्य लौसारः, नागालैण्डे हॉर्नबिलः उत्सवः। शास्त्रीयनृत्येषु मणिपुरनृत्यं विश्वप्रसिद्धम्। असमप्रदेशस्य बिहुनृत्यमपि सुप्रसिद्धमस्ति। पूर्वोत्तरभारतस्य मुख्यपर्यटनस्थलेषु असमराज्यस्य काजीरङ्गाराष्ट्रीयोद्यानं, मेघालये माक्सिन्राम्, चेरापुञ्जी च स्थानद्वयं वर्तते। अत्र सर्वाधिका वर्षा भवति।
अरुणाचलप्रदेशस्य तवाङ्गोम्पा, ज़ीरो वेली, मणिपुरस्य लोकटक् सरोवरश्च सन्ति। अत्र सम्पूर्णे विश्वे एकमात्रं राष्ट्रीयप्लवमानम् उद्यानं लोकटक् सरोवरे प्लवते। असमप्रदेशे ब्रह्मपुत्रनद्यां स्थितः माजुलीद्वीपः संसारस्य बृहत्तमः नदीद्वीपः वर्तते। एतेषु राज्येषु अनेकानि राष्ट्रीय उद्यानानि अपि सन्ति। अरुणाचलप्रदेशे नामदफा राष्ट्रीयोद्यानम् अस्ति। मेघालयस्य नोकरेक् राष्ट्रीयोद्यानमपि सुप्रसिद्धमस्ति। प्रियछात्राः, यदि वयं मानचित्रं पश्यामः तर्हि जानीमः यत् एतेषां राज्यानां सीमा नेपाल्, चीन्, म्यान्मार्, भूटान्, बाङ्ग्लादेश् इत्येतैः पञ्चभिः देशैः सह योज्यते। एतेषु राज्येषु क्षेत्रफलदृष्ट्या अरुणाचलप्रदेशः बृहत्तमः प्रदेशः तथा लघुतमः सिक्किमप्रदेशः वर्तते। पूर्वोत्तरराज्येषु चतुश्चत्वारिंशदधिक-नवदशशततमे ख्रीष्टाब्दे अप्रैल मासस्य 14 दिनाङ्के अत्र मणिपुरे राष्ट्रवादीनेता सुभाषचन्द्रबोस् महाभागः प्रथमवारं भारतीयध्वजस्य आरोहणम् अकरोत्। प्रियछात्राः, उत्तरपूर्वीयभारतं भारतदेशस्य केवलम् एकः भागः न अस्ति, सः तु भारतस्य आत्मनः अभिन्नः अमूल्यः च अंशः अस्ति। एतानि राज्यानि भारतवृक्षे पुष्पस्तबकसदृशानि विराजन्ते। एतानि क्षेत्राणि एकता मध्ये विविधता इति भारतस्य विचारं दर्शयति। आगामी अवकाशे वयं निश्चयेन स्वर्गसदृशानि एतानि राज्यानि भ्रमणार्थं गमिष्यामः। पश्येत् कोडम् ऐशान्यं भारतस्य मनोहरं पाठेन वयम् अवगतवन्तः भारतभूमेः गुणगौरवं वर्धते। प्राकृतिकसौन्दर्यदृष्ट्या सांस्कृतिकदृष्ट्या एकेन भ्रात्रा सह सप्तभगिनीनां दर्शनं पर्यटकानां कृते सर्वदा आकर्षणकेन्द्रं भवति। अस्तु प्रियछात्राः, अहम् आशासे यत् अस्यां कक्षायां भवन्तः एतेषां मनोहराणां राज्यानां विषये नूतनं रुचिकरं च ज्ञानं प्राप्तवन्तः। अद्यतनीयं सत्रं भवतां सर्वेषां कृते उपयोगी स्यात् इति कल्पयित्वा अहम् अधुना विरमामि। धन्यवादः। नमो नमः। पठतु संस्कृतं, जयतु भारतम्।